गान्धारनीलोपला कैवर्तककेशवः पाराशर्यवचः सरोजममलम् गीतार्थकन्दोत्कटम् नानाख्यानककेसरं हरिकथा सम्बोधनाबोधितम् लोके सज्जन षट्पदैरहरहात् भारत पंकजं कलिमल भूयाद्भारतपङ्कजं कलिमला प्रध्वंसिनः श्रेयसे श्रेयसे मूकं करोति वाचालम् मूकं करोति वाचालम् पङ्गुं लङ्घयते गिरिम् यत्कृपातमहं वन्दे परमानन्दमाधवम् यं ब्रह्मा वरुणेन्द्र रुद्रमरुतः स्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुः सुरासुरगणा देवाय तस्मै